हरिः ॐ अथ श्रीमद्भगवद्गीता षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिज्ञानयोगं व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधस्त्यागस्यान्तिरपैशुनम् दयाभूतेष्वलोलत्वम् आर्दवं क्रीरचपलम् तेजः क्षमाधृतिस्योचमद्रोहो नातिमानिता भवन्ति सम्पदं दैवीमभिजातस्य भारत दम्भो दर्पोऽभिमानस्य क्रोधः पारुष्यदेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीं दैवीसंद्विमोक्षाय निबन्धायासुरीमता मासुचः सम्पदं दैवीमभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरसः प्रोक्ता आसुरं पार्थमे शृणु प्रवृत्तिं च निवृत्तिञ्च जनानविगुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरमीश्वरम् अपरस्परसम्भूतम् किमन्यत्कामहैतुकम् एताम् दृष्टिमदष्टभ्यमष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतोहिताः काममाश्रित्य दुष्पोरम् दम्भमानमदान्विताः गृहीत्वा सद्ग्राहान् प्रवर्तन्ते असुचिंव्रताः चिन्तामपरिमेयान् चाप्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशसतेर्बद्धाः कामक्रोधपरायणाः ईहम् ते कामभोगार्थमन्यायेनार्थसञ्चयान् इदमद्य मया लब्धमिदम् प्राप्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतस्य चापरानपि ईश्वरोऽहमहम् भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि कोज्ञोऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिश्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्तामोहजालसमामृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु चौ त्मसम्भावितास्तब्दाधनमानवदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलम् दत्तम् कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं द्विषत क्रूरान् संसारेषु नराधमान् क्षिपां यजस्रमशुभामासुरीष्वेव यो योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि कामप्राप्त्यैव कौन्तेय ततो यान्त्यधमाम् गतिम् त्रिविधम् नरकस्येदम् द्वारम् कामः क्रोधस्तथा लोभस्तस्मादेतत्रयं त्यजेत् एतैर्विमुक्तः कौन्तेया तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः स्वेयस्ततो याति पराम् गतिम् यस्यास्त्रविधिमुत्सृज्य वर्तते कामकारतः न सिद्धिमवाप्नोति न सुखम् न पराङ्गतिम् तस्माच्छास्त्रम् प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः